नमस्कार मित्राणि, शुभसन्ध्या। OSSTT मध्ये ये सन्ति तेषु केचन विद्यार्थिनां कश्चन निवेदनम् आसीत् किञ्चित् सिलेबस् विषये भवन्तः ज्ञापयन्तु इति। अतः तेषां कृते एव अद्यतनसत्रमस्ति सिलेबस् सम्पर्के। यदस्माकं पाठ्यक्रमः अस्ति तस्मिन् विषये इदानीं वयं चर्चां कुर्मः। अस्माकं संस्कृतविषये किं पठनीयं किं च न पठनीयं, कथं पठनीयं, कस्मिन् विषये अधिकं ध्यानं दातव्यम्, एतेषु सर्वेषु विषयेषु अस्माकं सम्प्रति अत्र चर्चां वयं कुर्मः एव। ते प्रारम्भं कुर्मः। ये केपि नूतनाः सन्ति ते तु एव अत्र भवन्तः द्रष्टुम् अर्हन्ति एव, प्रत्येकं विषयं सम्यक् रूपेण ज्ञातुम् अर्हन्ति। तथापि ये केपि अस्माकं पुरातनानि सन्ति एव तेपि अत्र एकवारं पश्यन्तु। सामान्यरूपेण इदानीं परिवर्तितम् अपि अस्ति एव। प्रारम्भं कुर्मः एव। एतदस्ति संस्कृतभारतीपक्षतः पत्राचारसंस्कृतम् इति एकं योजना अस्ति। यदि भवन्तः सम्यक् रूपेण संस्कृतं न जानन्ति अथवा संस्कृत इतरजनाः यदि भवतः समीपे यदि कस्यचित् अस्ति, तस्य यदि संस्कृते रुचिः अस्ति, यदि सः संस्कृतं पठितुम् इच्छति तत्र भवन्तः सहायतां कर्तुम् अर्हन्ति। 4 सोपानानि पुस्तकानि सन्ति, तेन सह संस्कृतम् अनर्गलरूपेण वक्तुम् अर्हति। सम्पर्कार्थं भवन्तः संस्कृतभारत्या कश्चन कार्यकर्तृभिः सह सम्पर्कं कर्तुम् अर्हन्ति एव। तर्हि पश्यन्तु, क्लासिकल् टीचर् संस्कृतमध्ये के विषयाः सन्ति इत्युक्ते संस्कृतं तत्र भाषा संस्कृतस्य तत्र विभागद्वयं भवति। एकं तत्र आगच्छति संस्कृत पेडागोजी अथवा टीचिङ्ग् मेथड् सम्पर्के शिक्षादानपद्धति, अन्यम् एकम् अस्ति भाषाज्ञानम्। उभयविषयाः एव सरलौ, पुनश्च उभयविषये अपि चिन्तयामः चेत् कष्टं भवति कदाचित्। एकवारं पश्यन्तु, शिक्षादानपद्धतिमध्ये के विषयाः सन्ति। प्रारम्भिकसमये अस्ति शिक्षादानपद्धति, तत्र प्रथम अन्विति भवति संस्कृतशिक्षणम्। एतस्मात् सन्दर्भात् 10 अङ्काः आगच्छन्ति। अत्र के बिन्दवः सन्ति इति एकवारं पश्यन्तु। प्रारम्भिकसमये अस्ति संस्कृतशिक्षणस्य सामान्यम् उद्देश्य महत्त्वं च, संस्कृतं किमर्थं पठनीयं, संस्कृतभाषायाः महत्त्वं किम् अस्ति, एतस्मात् सन्दर्भात् एव प्रश्नाः भवन्ति। विश्वस्तरे संस्कृतस्य किं महत्त्वम् अस्ति, वैदेशिकानां संस्कृतक्षेत्रे किं किं योगदानम् अस्ति, एतस्मिन् विषयेषु एव अत्र एतस्मात् सन्दर्भात् एव प्रश्नाः आगच्छन्ति। अत्र द्वितीय अस्ति पुनः प्राथमिकस्तरे संस्कृतभाषायाः महत्त्वम्, अर्थात् प्राथमिकस्तरे वयं किमर्थं संस्कृतभाषां पाठयामः। द्वितीये उत्कले संस्कृतस्य किं महत्त्वम् अस्ति, एतयोः विषये एव प्राथमिकस्तरे अस्माकं चर्चायाः बिन्दुः एव भवति एव। प्राथमिकस्तरे किमर्थं वयं पाठयामः एतदेव अत्र मुख्य अंशः भवति। अग्रे अस्ति संस्कृतशिक्षया सुगमं कौशलं, यत् अस्माकं LSRW अस्ति, लर्निंग क्षम्यतां लिसनिंग, स्पीकिंग, रीडिंग एंड राइटिंग। संस्कृतभाषया वदामः चेत् श्रवणं, भाषणं, पठनं, लेखनम्, अथवा अपि अस्ति श्रवणं, वाचनं, पठनं, लेखनम्। एतेषां विषये एव प्रश्नाः भवन्ति। अतः आहत्य 10 अङ्कानाम् एव एतस्मात् सन्दर्भात् आगच्छति एव। अत्यन्तं महत्त्वपूर्णभागः भवति। इत्युक्ते संस्कृतशिक्षया सुगमं कौशलं, द्वितीयमस्ति संस्कृतशिक्षया उद्देश्य महत्त्वमेव। अतः यदि भवन्तः एतस्मिन् सन्दर्भे सम्यक् रूपेण पश्यन्ति निश्चयेन भवन्तः 10 अङ्कतः 10 अङ्कान् आनेतुं शक्नुवन्ति एव। अत्यन्तं सरलः भागः अस्ति, तथा कष्टदायकं न भवति एव। परवर्ती प्रश्नान् पश्यामः एकवारं। परवर्ती अन्वितिं पश्यन्तु। अत्र भाषाशिक्षा सम्पर्के एव अन्वितिः अस्ति एव। यूनिट् 2 भवति। लाङ्ग्वेज् एजुकेशन् कथं वयं पाठयामः, भाषां कथं पाठनीयं तस्मिन् सन्दर्भे अस्ति। अत्र केवलं पद्धतीनां सम्पर्के एव अधिकाधिकप्रश्नाः भवन्ति। 10 अङ्कानां प्रश्नः भवति। अत्र प्रारम्भिकसमये अस्ति व्याकरण अनुवादपद्धति, यदस्माकं पुरातनपद्धतिं भवति, व्याकरण अनुवादपद्धति अथवा भण्डारकरपद्धति। पुनश्च अस्ति प्रत्यक्षपद्धति। प्रत्यक्षपद्धतिमध्ये भवति संस्कृतं संस्कृतेन कथं पाठनीयं, तत्र या कापि अस्माकं किमिति वदामः सोपानानि सन्ति, तेषां विषये अपि चर्चा भविष्यति। अग्रे अस्ति परोक्षपद्धति, अन्वयपद्धति। परोक्षपद्धति कुत्र प्रचलति, एतस्य गुणः कः, गुणाः के सन्ति, दोषाः के सन्ति, तस्मिन् विषये चर्चा करणीया। अन्वयपद्धति पद्यशिक्षणे चलति, तत्रापि कथं तस्य व्यवहारः इत्यादि विषये। पुनश्च व्याकरणपाठनाय आरोहपद्धति, अवरोहपद्धति, पद्धतिद्वयमपि सन्ति, तस्योः विषये अपि चर्चा एव करणीया अस्ति एव। अतः एतद् अंशः अपि अयम् अंशः अपि किं भवति, अत्यन्तं महत्त्वपूर्णं भवति। यतोहि एतस्मिन् भागे किं भवति, केवलं पद्धतीनां सम्पर्के एव चर्चा भवति। अतः भवन्तः एतत् पठनार्थं संस्कृतशिक्षणम् इति पुस्तकं भवन्तः ग्रहीतुम् अर्हन्ति एव। पुस्तकालयेषु एव प्राप्तं भवति एव। परवर्ती अस्ति संस्कृतभाषासाहित्यशिक्षणपद्धतीनां सम्पर्के। केवलं शिक्षणपद्धतिसम्पर्के चर्चा जाता, इदानीं
भाषासाहित्यशिक्षणपद्धतीनां सम्पर्के चर्चां कुर्मः। तत्र गद्यशिक्षणस्य किम् उद्देश्यमस्ति, गद्यशिक्षणाय कानि कानि सोपानानि सन्ति, एतस्मिन् सन्दर्भे प्रश्नः भवति। पुनश्च पद्यशिक्षणाय कानि कानि सोपानानि सन्ति, किं किम् उद्देश्यानि सन्ति, पुनश्च व्याकरणपाठनाय का पद्धतिः अस्ति, किं तस्य लक्ष्यम् अस्ति, एतस्मिन् सन्दर्भे भाषासाहित्यशिक्षणपद्धतिमध्ये एव चर्चा भविष्यति एव। यदि चिन्तयामः, पुनश्च अत्यन्तं महत्त्वपूर्णं भवति परीक्षणं मूल्याङ्कनं। अस्माकं सामान्य पेडागोजी मध्ये अपि अयं भागः भवति। अतः परीक्षणं पुनश्च मूल्याङ्कनसन्दर्भे अपि चर्चां कुर्मः। पुनश्च तदर्थमपि का योजना करणीया, कानि कानि साधनानि आवश्यकानि, एतेषां विषये अपि आवश्यकता अत्यन्तं भवति। अतः भाषासाहित्यशिक्षणपद्धतिमध्ये किं किम् अस्ति, गद्यशिक्षणस्य, पद्यशिक्षणस्य, व्याकरणशिक्षणस्य किम् उद्देश्यं, पुनश्च महत्त्वं, पुनश्च का पद्धतिः आवश्यका, का पद्धतिः वयम् आचरामः, एतेषां विषये अत्र भाषासाहित्यशिक्षणमध्ये चर्चा भवति एव। परवर्ती भागं पश्यामः, द्वितीयभागः अस्ति एव ग्रुप् बी मध्ये भाषाज्ञानं स अत्र पश्यति। भाषाज्ञानमध्ये भवन्तः द्रष्टुम् अर्हन्ति सन्दर्भगतप्रश्नाः सन्ति, अर्थात् अनुच्छेदद्वयं भवति। संस्कृतभाषायाः मौलिकज्ञानार्थं कश्चन गद्यसन्दर्भात् प्रश्नः भविष्यति। यथा 150 युक्तः कश्चन गद्यः भवति, तत्र हितोपदेशः भवतु अथवा पञ्चतन्त्रात् एव प्रश्नाः भविष्यन्ति, तस्मात् एव अनुच्छेदः भवति, तस्मात् एव प्रश्नाः एव समागमिष्यन्ति एव। पञ्चप्रश्नाः भविष्यन्ति, तस्मात् एव अस्माकम् उत्तराणि लेखनीयानि। 10 अङ्कानाम् एव अनुच्छेदः भवति। तथैव पद्यसन्दर्भात् अपि भवति। पद्यसन्दर्भे मेघदूतं भवतु अथवा यत्किमपि भवतु एव, मेघदूतं भवति। मेघदूतात् एव प्रायतः एव आगच्छन्ति, अन्यस्मात् एव न आगच्छन्ति। मेघदूतात् एव कश्चन अंशं च तत्र ददाति, तस्मात् एव प्रश्नाः भवन्ति। तस्य एव व्याकरणसन्दर्भात् प्रश्नः, पुनश्च शब्दस्य अर्थम्, एवं प्रकारेण तत्र प्रश्नाः भवन्ति 5 अङ्कानाम्। अतः आहत्य 10 अङ्कानाम् एव प्रश्नः अत्र भवति एव। पूर्वमेघः अस्ति, अभिज्ञानशाकुन्तलात् अपि प्रश्नाः भवितुम् अर्हन्ति, श्लोकात्, समासप्रकृतिपत्ते इत्यादि सन्दर्भात् एव प्रश्नाः प्रायः भवन्ति। परवर्ती यूनिट 5 यदि पश्यन्ति, तत्र यूनिट 5 मध्ये अस्ति भाषागतविषयाः। सामान्यतः अत्र केवलं व्याकरणसम्बन्धीयप्रश्नाः भविष्यन्ति, शब्दरूपात् भविष्यन्ति, पुनश्च सर्वनामात् अपि प्रश्नाः, पूर्णवाचक ये संख्याः सन्ति तेषां सन्दर्भे, पुनश्च संख्यावाचक पूर्णवाचक शब्दनिर्माणं, कृदन्त, तद्धित, स्त्रीप्रत्यय एतस्मात् सन्दर्भात् अपि प्रश्नाः भवन्ति। तदुपरान्त शब्दज्ञानाय अपि पारिभाषिकशब्दाः ये सन्ति व्याकरणगताः, तेषां विषये अपि चर्चा भवति। अन्ते यदि पश्यामः सन्धि, णत्वविधि, षत्वविधि, एतेषां विषये अपि शुद्धरूपम् अपि चयनं कर्तुमपि एतस्मिन् सन्दर्भे प्रश्नाः भवन्ति। अतः सामान्यरूपेण पश्यामः चेत् अत्र अयम् अंशः व्याकरणसन्दर्भे एव अस्ति। अतः एतस्मिन् सन्दर्भे भवन्तः निश्चयेन 10 अङ्कान् आनयन्तु, तदर्थमपि प्रयासं कुर्वन्तु। यूनिट 6 एव एकवारं पश्यामः। यूनिट 6 मध्ये अस्ति अन्तिमसोपानम् अस्ति, अन्तिमं भागं भवति। गद्यं, कविता, नाटकादि सन्दर्भात् एव प्रश्नाः भवन्ति। अत्र लिखितमस्ति केषां जीवनी सन्दर्भात् प्रश्नाः भविष्यन्ति। भासः, कालिदासः, भवभूतिः, दण्डी, बाणभट्ट, भर्तृहरिः, जयदेवः, विक्रमभट्टः, श्रीहर्षः, एतेषां कवीनां सन्दर्भात् जीवनीतः एव प्रश्नाः प्रायः भविष्यन्ति। तेषां कृतितः एव अधिकाधिकप्रश्नाः भवन्ति। कदाचित् किञ्चित् भिन्नरूपेण अपि प्रश्नः भवति, अन्यथा सामान्यरूपेण यदि चिन्तयामः तर्हि अन्ये प्रश्नाः प्रायः एतस्मिन् कृतिसन्दर्भात् एव प्रश्नाः भवन्ति। 10 अङ्कानाम् एव प्रश्नः भवति एव। अत्र यदि भवन्तः यदि सम्यक् रूपेण यदि अभ्यासं कुर्वन्ति, प्रयासं कुर्वन्ति, तर्हि भवन्तः अवश्यम् एतस्मिन् सन्दर्भे अपि सफलतां प्राप्स्यन्ति। परवर्ती सन्दर्भे पश्यामः, एतत् पश्यन्तु, एतत् सहायकग्रन्थसूची एव BSc पक्षतः एव प्रकाशितम् अस्ति। संस्कृतवल्लरी पुस्तकं, पुनश्च संस्कृतसाहित्यमञ्जरी, 9मी कक्षायाः अस्ति, अन्य एका अस्ति 10मी कक्षायाः। एतत् पुस्तकद्वयं भवन्तः सम्यक् रूपेण अध्ययनं कर्तुम् अर्हन्ति, यतोहि एतस्मात् सन्दर्भात् प्रायः अधिकाधिकप्रश्नाः भवन्ति एव। परवर्तीकाले अस्ति संस्कृतव्याकरणप्रदीपः, संस्कृतव्याकरणप्रकाशः, 9मी 10मी कक्षायाः पुस्तकद्वयं वर्तते। एतयोः पुस्तकयोः अपि भवन्तः सम्यक् रूपेण अध्ययनं कर्तुमपि अर्हन्ति। +2 ये छात्राः सन्ति तेषां कृते व्याकरणदर्पणम् इति पुस्तकं वर्तते एव। तत् पुस्तकमपि भवन्तः पुस्तकालयात् अपि क्रेतुम् अर्हन्ति। बहु 60 रूप्यकाणां भवति पुस्तकस्य मूल्यं, तदपि भवन्तः कृत्वा तस्यापि अध्ययनं कर्तुम् अर्हन्ति। सामान्यरूपेण वदामि, यदि भवन्तः एतत् पुस्तकद्वयं यदि क्रीणवन्ति तर्हि व्याकरणदर्पणस्य आवश्यकता नास्ति एव।
यदि व्याकरणदर्पणं यदि कृण्वन्ति तर्हि संस्कृत व्याकरणप्रदीप अथवा पुनश्च संस्कृतव्याकरणप्रकाश एतयोः अपि आवश्यकता नास्ति एव। अन्ते अस्ति संस्कृतभाषाशिक्षण पुनश्च शिक्षादानपद्धति BSc ओडिशा पक्षतः प्रकाशितं भवति। तदपि भवन्तः पुस्तकालयात् क्रेतुम् अर्हन्ति। अन्यथा मम समीपे एतस्य PDF अपि अस्ति। PDF निमित्तं भवन्तः टेलिग्राम समये प्रविशन्तु, तदा भवन्तः लिङ्क् प्राप्स्यन्ति, तेनैव भवन्तः डौन्लोड् करिष्यन्ति पुस्तकम्। इतोपि भवन्तः सहायकग्रन्थसूचिरूपेण +2 पुनश्च +3 मध्ये कस्यचित् विश्वविद्यालयेषु यत्र मेघदूत इत्यादि विषयाः सन्ति तानि भवन्तः पठितुम् अर्हन्ति एव। अतः सामान्यरूपेण वदामः चेत् एतत् सामान्यरूपेण लघुरूपेण एव अस्माकं OSST सिलेबस् मध्ये एव अस्ति। यदि भवन्तः सम्यक् रूपेण एतेषु विषयेषु चर्चां कुर्वन्ति, पठन्ति तर्हि अवश्यं सफलतां प्राप्स्यन्ति। अस्तु मित्राणि, धन्यवादः। पुनः मिलामः अग्रिमसत्रे। तावत्पर्यन्तं विरमामि। भवन्तः अध्ययनाय यूट्यूब् तः अपि पठितुम् अर्हन्ति। अस्माकं चैनल् मध्ये सम्पूर्णसंस्कृत सिलेबस् उपलब्धः अस्ति। विरमामि मित्राणि, धन्यवादः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।